ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मादि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि व्रतं वदिष्यामि सत्यं वदिष्यामि अन्नामवतु तद्वक्तारमवतु अवतु मां भवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः वेदा अमृतेन वृताम्बरीं तस्मै ब्रह्मज ब्रह्माज आयकीर्तिं प्रजां ददुः भागधेगे नैवैनं प्रणयति ब्राह्मणः विषयवृद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिवृद्धरति यावदेवैर्देवतास्ताः सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यान्ना श्रीरङ्गेर्तगे देता एव देवता प्रीणाति पर्याप्त्यानन्तरागाग सर्वस्तोमोति रात्रवत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेनाप्नोति सर्वं जगति आगृत्याग्ने हविषादशाना घृतप्रतीको घृतगो निरेधि घृतं वेत्वा मधतार्गव्यं पितेव पुत्र अभिरक्षतादिमौ शतमानं भवति शताघपुरुषः शतेन्द्रियः आयुष्केवेन्द्रिये प्रतिष्ठति श्री अल्वेल मंगा पद्मावती समेत लक्ष्मी कल्याण प्रसन्न वेंकटेश्वर स्वामी देवता प्रसादेन विद्यमानस्य नूतन व्यापारे दिन दिन प्रवर्धमान सिद्धिरस्तु तथास्तु श्री अन्नपूर्णा विशालाक्षी समेत काशी विश्वेश्वर स्वामी देवता परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा समस्त सन्मंगलावाप्ति द्वारा महालक्ष्मी परिपूर्ण अनुग्रह प्रसाद सिद्धिरस्तु गुरुदेवता परिपूर्ण अनुग्रह प्रसाद सिद्धि द्वारा राजद्वारे राजमुखे सर्वदा सर्वत्र दिग्विजयता सिद्धिरस्तु तव संकल्पित सकल कार्य सानुकूल्यता सिद्धिरस्तु तथास्तु सत्या एताः आचरस्सन्तु सत्याः सन्तु विद्यमानस्य कामाः रोचनो रोचमान शोभन शोभमान कल्याणः सुमङ्गलेर्यं मधुर्भागं समेतस्य सौभाग्यमस्यै तत्त्वागाधास्तं विपरीतना सौभाग्यमस्यै तत्त्वागाधास्तं विपरीतना ॐ शान्ति शान्ति शान्तिः తీసుకురావడం వల్ల ఫ్యామిలీ అందరూ అంత ట్రావెల్ చేయకుండానే ఎంజాయ్ చేసే ప్రాసెస్ చూడవచ్చు. సో చాలా బాగుంది అండ్ అందరికీ అందుబాటు ధరల్లో మంచి ఫుడ్తో క్వాలిటీతో ఫుడ్తో వారు ముందుకెళ్తున్నారు. అది ఆశీర్వదించాలని కోరుకుంటున్నారు. స్థానికంగా కార్పొరేటర్ గారు ఈ ప్రోగ్రామ్ని వాళ్ళకి ఆశీర్వదించడం జరిగింది. చాలా చాలా సంతోషం. వాళ్ళకి మరొకసారి ఆశీర్వదిస్తున్నాం. ध्रुवं ध्रुवेण हविषा तस्मै देवाधिप्रवन्न अगं च ब्रह्मणस्पतिः अगं मुहूर्तः शुभ